कृष्ण। व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। उपदेशे जनुनासिक इति सूत्रस्य व्याख्यानं प्रचलति। भाष्यस्थं यत् व्याख्यानं तत् सञ्जातमासीत् पूर्वमेव। अनन्तरं पूर्वदिने तत्र प्रौढमनोरमायाम् उपदेशे जनुनासिक इति सूत्रव्याख्यानविषये किं लिखितं तदपि तत्र व्याख्यातम् आसीत्। अद्य लघुशब्देन्दुशेखरे कीदृशः विचारः उपदेशे जनुनासिक इति सूत्रे उपदेशपदमादाय वर्तते सः विचारः भवतां समक्षं प्रस्तूयते। तत्र सामान्येन उपदेशे जनुनासिक इति सूत्रस्य विषये तत्र प्राधान्येन तत्र न किमपि लिखति नागेशभट्टः, किन्तु उपदेश आद्योच्चारणम् इति पदमादाय तत्र स्वकीय व्याख्यानं प्रस्तौति। कथयति आद्यम उच्चारणम् इत्यर्थः। आद्योच्चारणं नाम आद्यं यत् उच्चारणम् इति आद्योच्चारणम्। अत्र आद्योच्चारण इत्यत्र कर्मधारे समासः। आद्योच्चारणम् इति अर्थः उपदेश शब्दस्य तदैव भवति यदा भावे घ प्रत्ययः क्रियते पूर्वोक्तिशादिसर्जने धातुः। अतः भावे घ इत्यत्र वर्तते। तत्र केषाम् उपदेशः ग्राह्यः आद्योच्चारणं ग्राह्यः तत्र उपस्थितत्वात् एतद् व्याकरणशास्त्रस्य प्रवर्तकाः ये आचार्याः पाणिनिकात्यायन पतञ्जलयः तेषाम् एव उच्चारणम् आद्यम् उच्चारणं ग्राह्यम् इति व्याख्याति। तच्च प्रत्यासत्य एतत् शास्त्रप्रवर्तकाचार्याणामेव एवं रूपेण एतस्य व्याख्यानं कृतवान्। आद्यत्वं च किमस्ति? आद्यत्वं च छात्र अज्ञात स्वस्वरूप ज्ञापकत्वम् एतस्मिन् विषये ह्यः अपि उक्तमासीत्। तत्र उपदेश शब्दस्य आद्योच्चारणम् इत्यर्थः कथं निष्पद्यते? अत्रोच्यते नागेशेन उपस्य आद्यर्थत्वात् दिशेः उच्चारणक्रियत्वात्। उपशब्दः आद्यर्थकः अत्र वर्तते, दिश धातुः उच्चारणार्थे वर्तते। उपदेशः नाम आद्योच्चारणम् इति आयाति। अतएव एकाच उपदेशे इति सूत्रे कैयटेन उक्तम् इत्संज्ञा विधौ उच्चारणवचनः उपदिशेर्गृह्यते। उच्चारणवचनः उपदिशेः अर्थात् उपदेश शब्दः अत्र भावघयन्तः गृह्यते। एवं रूपेण कैयटेन उक्तम् इत्संज्ञा विधौ उच्चारणवचनः उपदिशेर्गृह्यते। कुत्र? एकाच उपदेशे स्थिति इति सूत्रे। आदेच इत्यत्र एवमेव तत्र एकाच उपदेशे शिति अत्र अथ च एकं सूत्रम् अपरम् अपि वर्तते तत् कथयामि।
तत्र एकाच उपदेशेष्यति आदेच उपदेशेष्यति सूत्रद्वयम्। तो अत्र तत्र उभयोः अपि सूत्रयोः यः उपदेशशब्दः सः तत्र आद्योच्चारणार्थकः इति सर्वैः स्वीकृतं वर्तते। एवं अत्र एतादृशं व्याख्यानम् अत्र विहितं वर्तते। अत्र पुनः अपि प्रतिपादयति येषां स्वरूपज्ञानाय पूर्वम् उच्चारणं तेषाम् एव उपदेशव्यवहारः एवं रूपेण एतस्य व्याख्यानं विदधाति। अत्र पुनः अपि कथयति यत्र येषां स्वरूपज्ञापनाय अपूर्वम् उच्चारणम्, अपूर्वम् आद्यमेव अपूर्वं भवति इत्यर्थः। आद्यम् उच्चारणं नाम अपूर्वम् उच्चारणं तेषाम् एव उपदेशव्यवहारः इति एतस्य तात्पर्यम्। इति तत्र सूत्रे भाष्येपि उद्देशस्य प्रातिपदिकानां नोपदेशः, प्रातिपदिकानाम् उपदेशः न भवति अपितु उद्देशः भवति। कथं तेषाम् अपूर्वोच्चारणाभावः, यतोहि तेषां प्रसिद्धिः लोके वर्तते एव, अतः अपूर्वत्वं तत्र नास्ति इति कृत्वा उद्देशः भवति, उपदेशः न भवति। अत्र उपदेशपदार्थः कः, उद्देशपदार्थः कः इति पूर्वमेव विचारितमासीत्। प्रत्यक्षम् आख्यान उपदेशः गुणैः प्रापणम् उद्देशः इति भाष्यकारेण अपि तत्र उपदेश शब्दस्य विषये प्रत्यक्षतः आख्यानम् अपूर्वतया तत्र आख्यानं भवति, स उपदेशः कथ्यते। यश्च तत्र गुणैः प्रापणं, तत्र गुणैः प्रापणम् अप्रधानतया तेषां तत्र कथनं यत्र भवति तत्र उद्देश शब्दस्य व्यवहारः भवति। एवं प्रत्यक्षमाख्यानो उपदेशः इत्युक्तं तस्य च उक्त एव अर्थः, उक्त एव अर्थात् अपूर्वोच्चारणम् आद्योच्चारणं स एव उपदेशः, उद्देशस्य अप्रधानतया उच्चारणं पूर्वस्य कथितस्य उच्चारणम् एवं रूपेण तत्र तथा व्याख्यानं भाष्येपि विहितमस्ति। एतेपि तथैव एतस्य व्याख्यानं कुर्वन्ति। अधुना नागेशभट्टः स्वकीयं मतं प्रस्तौति। सः कथयति परे तु उपदेश इति किमर्थम् अभ्र अपः कः पुनरुद्देशोपदेशोर्विशेषः इति भाष्ये उक्तम्। अयं भाष्यग्रन्थः पूर्वं तत्र भाष्येपि व्याख्यातः वर्तते, अधुनापि एतस्मिन् विषये कथ्यते। अभ्र अपः इत्यत्र यः इति वर्तते, यस्य अनुनासिकत्वं जातम् आङ्गुनासिकच्छन्दसि इति सूत्रेण तस्यापि लोपः न भवेत् इति कृत्वा अत्र उद्देशस्य नासिक इति सूत्रे उपदेश इति पदस्य ग्रहणं वर्तते इति भाष्ये व्याख्यातम्। पुनः तत्र भाष्ये उद्देशशब्दस्य विचारः उपदेशशब्दस्य विचारः कृतः। प्रत्यक्षमाख्यानो उपदेशः गुणैः प्राप्नौ उद्देशः इति रूपेण तस्य विषये कथयति। कः पुनः उपदेशोपदेशयोर्विशेषः इति भाष्ये उक्तं। तत्र प्रत्यक्षम् आख्यानो उपदेशः गुणैः प्राप्नौ उद्देशः एवं रूपेण अत्र व्याख्यातम्। चेदत्र भावघयन्तः उपदेशशब्दः गृह्यते तत्र कः दोषः? अत्र कथयति यद् गुणैः प्रापणम् उद्देशः यदा उद्देश शब्दस्य लक्षणं कृतं वर्तते तत्र लृटः सत्त्वा इति सूत्रेण लृटः स्थाने तत्र शत्रुशानच् प्रत्यययोः तत्र विधानं भवति, आदेशत्वेन विधानं भवति। अत्र सत्पदेन
शत्रिशानच प्रत्यययोः विधानं वर्तते। फलतः अत्र यथा लटः शत्रिशानच प्रथमा समानाधिकरणे इत्यस्मिन् सूत्रे प्रत्यक्षतः शत्रिशानच प्रत्यययोः कथनं वर्तते तथा अत्र नास्ति। लटः सत्वा इति सूत्रे अत्र सत्पदेन तत्र शत्रिशानच प्रत्यययोः कथनं वर्तते। फलतः गुणैः प्रापणम् अत्र वर्तते, उद्देशत्वं वर्तते न उपदेशत्वं। फलतः अत्र शानच प्रत्यय घटकस्य चकारस्य शकारस्य एवमेव तत्र शत्रि घटकस्य ऋकारस्य च इति संज्ञायाः प्रवृत्तिरेव स्यात्। एवमेव निष्ठा इति सूत्रं वर्तते। तत्तवतु निष्ठा इति सूत्रेण तत्र प्रत्ययस्य तवतु इति प्रत्ययस्य च निष्ठा इति संज्ञा भवति। अनन्तरं निष्ठा इति सूत्रेण प्रत्ययस्य तवतु प्रत्ययस्य च विधानं भवति। अत्रापि निष्ठा पदेन प्रत्ययस्य तवतु प्रत्ययस्य विधानं भवति इति कृत्वा अत्रापि गुणैः प्रापणं वर्तते। फलतः अत्र उपदेशत्वं नास्ति, उपदेशत्वाभावात् एतेषाम् इति संज्ञा न भवितुमर्हति। अतएव अत्र विचारयति लृटः सत्वा निष्ठा इत्यादि विहितानां शत्रिशानच तत्तवतु नाम अवयवस्य इति संज्ञानापत्तिः। कथं संज्ञानापत्तिः तत्र उक्तमेव यतः गुणैः प्रापणमत्र वर्तते, प्रत्यक्षवाक्यानं नास्ति इति कृत्वा अत्र उपदेशत्वाभावात् इति संज्ञायाः अप्रवृत्तिः स्यात्। अर्थात् अत्र उपदेशजन्यासीत् सूत्रस्य प्रवृत्तिर्न भविष्यति। एवमेव यानि चानि सूत्राणि सन्ति इति संज्ञाविधायकानि तेषां केषामपि अत्र प्रवृत्तिर्न भवेत्, यतोहि सर्वत्र उपदेशपदस्य अनुवृत्तिर्जायते। तथा एवमेव तत्र राजसूय सूर्य इत्यादि सूत्रे उपस्थापितानि यानि प्रातिपदिकानि एवं चित्याग्नि चित्ते च इत्यादि निपातानुमित क्यवादि प्रत्ययाः ये सन्ति। राजसूय इत्यत्र सूर्य इत्यत्र चित्याग्नि चित्ते इत्यत्र तत्र यतोहि भाष्य तत्र सूत्रकारः क्वचित्तु प्रकृतिम् आदाय प्रत्ययानां विधानं विदधाति प्रत्यक्षतया, क्वचिच्च तत्र सिद्धशब्दानां तत्र सूत्रे पाठं विदधाति। यथा राजसूय सूर्य इत्यादि सूत्रे, चित्याग्नि चित्तेज इत्यादि सूत्रे तत्र का प्रकृतिः कश्च प्रत्ययः एतस्य उल्लेखः न भवति, किन्तु तत्र तेषां प्रकृतिप्रत्ययानां तत्र अनुमानं क्रियते। फलतः तत्र तेषाम् अनुमानेन या सिद्धिः सा एव निपातना सिद्धिः इति उच्यते। तो अत्रापि निपातानुमिति यत्र क्यवादि ये प्रत्ययाः सन्ति तो तेषामपि यथा क्य प्रत्ययः क्रियते, ण्यत् प्रत्ययः क्रियते, यत् प्रत्ययः क्रियते। तो यत् इति तकारस्य, क्यप् इति तत्र तकारस्य ककारस्य, ण्यत् इति नकारस्य तकारस्य एतेषां समेषाम् इति संज्ञानापत्तिः स्यात्। कथं प्रत्यक्षतया तेषां प्रत्ययानाम् अविधानं। तो एवं एतेषां तत्र कथम् इति संज्ञा भवितुमर्हति। तथैव वदः सुपि क्यप्च इति सूत्रं वर्तते। तो वदः सुपि इत्याद्युच्चारयितुः तो नैतत् सम्बन्धि चेदुच्यते वदः सुपि क्यप्च इत्यत्र क्यप् आदाय इत्यत्र उच्यते, तर्हि इत्यत्रापि उच्चारितस्तु नैतत् समयेतत् सम्बन्धि तत्प्रत्ययः नास्ति। फलतः तया रीत्या तेषां क्यवादीनां संज्ञाविधानं न भवति। अतः किं करणीयम्? अतः करणघयन्तः उपदेशशब्दः स्वीकार्यः। तत्र तादृश स्वीकारे धातु सूत्र गणोनादि वाक्यलिंगानुशासन आगम प्रत्यादेशा उपदेशा प्रकृता एतेषां धात्वादीनां ग्रहणं भवति। तदा एते प्रत्ययाः ये अनुविदाः भवन्ति तेऽपि प्रत्ययत्वेन गृह्यन्ते इति कृत्वा तेषां संज्ञा भवितुमर्हति करणघयन्ते उद्देश्यशब्दस्य स्वीकारे। अतएव तस्यापत्यम् अत इय यदा इत्थं न्यासः क्रियते, यतो हि पूर्वमपि उक्तमासीत् यत् यानि सूत्राणि सन्ति तानि द्विधा पठितानि।
पृथक्तया पठितानि संहितया पठितानि सन्ति। यदा संहितया पठितानि भवन्ति तदा तस्यापत्यमिति एकं सूत्रम् अत इति एकं सूत्रं यदा पृथक् पृथक् पठ्यते किन्तु संहितायां तु तस्यापत्यम् अत इय इति स्वरूपं भवति चेत् अत्र तस्यापत्यम् अत इय इति न्यासः स्वीक्रियते। एतस्मिन् न्यासे तत्र अन्य शब्द सम्बन्धापत्यार्थस्य अनुक्त रूप शेषत्वम् अत्र आकरे उक्तं वर्तते। आकरे नाम भाष्ये कथितं वर्तते यत् तस्यापत्यम् अत इय इति न्यासे अन्य शब्द सम्बद्ध अपत्यार्थस्य अनुक्त रूप शेषत्वम् अत्र उच्यते। यतो हि तेषां तत्र पृथक्तया तस्मात् शब्दात् तत्र अपत्यार्थे प्रत्ययः भवति तस्मात् एवं न उक्तमस्ति। तर्हि अनुक्त रूप शेषत्वम् अत्र भाष्ये कथितमस्ति। तस्मात् अत्र सूत्रे उपदेश शब्देन उद्देश्यस्यापि ग्रहणं भवति। केवलम् अतः भाष्यकारः अपि तत्र उपदेश उद्देश्य शब्दयोः संकीर्णत्वम् उपवर्ण्य तत्र उपदेशने जनुनासिक इति उक्तिः वर्तते वार्तिककारस्य। तस्मिन् विषये पीयते कथयिष्यन्ति नागेशभट्टः। तस्मादत्र सूत्रे उपदेश शब्देन उद्देश्यस्यापि ग्रहणं वक्तव्यम्। अर्थात् अत्र तस्यापत्यमात इय इत्यत्र अनुक्तस्य तत्र अनुक्तायाः प्रकृतेः अपि ग्रहणाय एवं राजसूय सूर्य इत्यादि अनुमितानां प्रत्ययानां ग्रहणाय प्रत्ययानाम् एवमेव अन्यत्रापि तथा बोध्यम्। अत्र उपदेश शब्देन उद्देश्यस्यापि ग्रहणं भवति। एवं अभ्राव अपः इत्यादौ अपि उद्देशत्वात् अत्र औ इत्यस्य प्राप्तिः भवति संज्ञायाः तद्वारणाय अत्र उपदेश शब्दः अत्र सूत्रे पठ्यते। तो तेषां संग्रहो तेषां नाम धात्वादीनां अर्थात् अनुमित आदि प्रत्ययानाम् एवमेव प्रातिपदिकानां तेषां संग्रहः स्यात्। अस्य व्यावृत्तिः अस्य अर्थात् अभ्राव अपः इत्यत्र औ इत्यस्य संज्ञा न भवेत् तस्य व्यावृत्तिः येन भवति सः विशेषः कः अर्थात् एवं भूतः कः नियमः तत्र आश्रयणीयः येन एवं तत्र एतेषां समेषां समाधानम् अर्थात् अव्याप्तेः वारणम् अतिव्याप्तेश्च वारणं स्यात्। कथं करणीयम् इति प्रश्नः भवति। तत्संग्रहार्थमेव लोकव्यवहारेणापि तयोः संकीर्णत्वम् उपपाद्य एतद्व्यावृत्तेः तत्संग्रहाय च उपदेशने जनुनासीति वक्तव्यम्। अर्थात एतेषां समेषां संग्रह तत्र ग्रहणं स्यात्। लोक व्यवहारेपि तत्र उपदेश शब्दस्य उद्देश्य शब्दस्य संकीर्णता भाष्यकारेण उत्पादिता। यतो हि सामान्यतया तत्र उपदेश शब्दस्य व्यवहारः भवति यत्र शास्त्रं भवति तस्य यदा अपूर्व उपदेशः भवति तस्य नियमपूर्वकम प्रत्यक्षमाख्यान अर्थात नियमपूर्वकम अर्थात यथा आचार्यः तत्र आसने उपविश्य नियमेन प्राप्तस्य शिष्यस्य तत्र बोधनाय उपदेशं ददाति तस्मै। तादृशः तत्र यः कार्यविशेषः सः उपदेशः इति कथ्यते। यत्र तत्र विविधैः हेतुभिः तस्य कथनं भवति तदा तत्र उद्देशः सः कथ्यते। यथा कश्चन कञ्चित् पृच्छति देवदत्तस्य गृहं कथय सः कथयति अनेन मार्गेण पूर्वं गन्तव्यं ततः पश्चिमे गत्वा अनन्तरं तत्र दक्षिणे गत्वा वामभागे तस्य गृहं वर्तते एवं रूपेण उपदेशः भवति। एवं रूपेण कश्चन कथयति सः कथयति उपदिष्टो मे मार्गः अर्थात् एवं भूतः तस्य कथनं जातं यत् एवं प्रतीयते यत् प्रत्यक्षतया तस्य दर्शनं कार्यते तेन एवं तदा कथयति उपदिष्टो मे मार्गः इति उच्यते। एवं कदाचित् कश्चन एवं भूतः आचार्यः
यह केवलं शब्दानां स्वरूपं दर्शयति तेषां व्याख्यानम् उचिततया न विदधाति तदा कथयति कश्चन तत्र शिष्यः उद्दिष्टो मे अनुवाकः अयम् अनुवाकः मे उद्दिष्टः यद्यपि अनुवाकस्य उपदेशः भवति मार्गस्य उद्देशः भवति तथापि एवं रूपेण संकीर्णतापि उपदेश उद्देश शब्दयोः दृश्यते फलतः क्वचित् उपदेशपदेन उद्देशस्यापि ग्रहणं भवति उपदेशस्य तु ग्रहणं भवत्येव इति कथनस्य तात्पर्यं तत्र शास्त्रे उद्देशतया यानि कथितानि तेषामपि ग्रहणं स्यात् उपदेशत्वेन यानि कथितानि तेषामपि ग्रहणं स्यात् इति धिया अत्र उपदेशशब्दः करणगयन्तः क्रियते येन समेषां ग्रहणं भवितुमर्हेत् अन्यथा येषाम् आद्योच्चारणरूपः अर्थः यस्य वर्तते एतस्य उपदेशशब्दस्य ग्रहणं तत्र क्रियते चेत् तदा एतेषां संग्रहः न भवितुमर्हेत् तत्र प्रत्यक्षतया तेषाम् आख्यानस्य अभावात् अतएव वार्तिककारः एतेषां संग्रहाय अत्र उपदेशने जनुनासिक इति न्यासं कृतवान् उपदेशजनुनासिक सूत्रस्य तत्र प्रश्नः भवति किं पुनः उपदेशनं शास्त्रम् इत्युक्तं वार्तिककृतं तच्च शास्त्रपदेन कस्य ग्रहणं स्यात् शास्त्रपदेन तु सूत्राणामेव ग्रहणं भविष्यति किन्तु अत्र भाष्यकारः कथयति शास्त्रपदेन प्रयोगसाधनकरणभूताः धातुप्रातिपदिक प्रत्यय निपातागमाः एते कृत्यन्ते यद्यपि अत्र एवं रूपेण उपदेशजनुनासिक सूत्रे न प्रतिपादितम् यत्र उपदेशन इत्यनेन पुनरेदेशं शास्त्रम् एवं तथा प्रयोगः नास्ति किन्तु हलन्त्यम् इति सूत्रे एतादृशं कथनं वर्तते तत्र हलन्त्यम् इति सूत्रे व्यवसित पदार्थत्वेन एते कथिताः के पुनर्व्यवसिताः तत्र उक्तं धातु प्रातिपदिक प्रत्यय निपातागमादेशः एवं भाष्ये हलन्त्यमिति सूत्र भाष्ये तथा प्रतिपादनः अत्रापि तथा स्वीक्रियते यत् उपदेशनं नाम शास्त्रं शास्त्रपदेन तत्र प्रयोग शासन करणभूतः अतएव शास्त्रस्य का आवश्यकता वर्तते तो प्रयोग शासन साधनं यत्र वर्तते तस्य बोधनमेव शास्त्रस्य प्रयोजनं तत्र साधनभूताः के सन्ति धातु प्रातिपदिक प्रत्यय निपातागमादेशाः सन्ति तेषां बोधनं भवति तो हलन्तमिति सूत्रे व्यवसित पदार्थत्वेन भाष्ये उक्ता गृह्यन्ते एवञ्च तत्संग्रहः तत्संग्रहः नाम धातु प्रातिपदिक प्रत्यय निपातागमादेशानां संग्रहः स्यात् अब्र आव अपह इत्यादि स्थलेषु आव इत्यादीनाम् उपदेशजनुनासिक सूत्रेण इति संज्ञा न भवेत् तथा कश्चन नियमः करणः स्वीकरणीयः स एव नियमः उपदेशशब्दस्य करणघयन्तत्वेन स्वीकरणम् अतएव अत्र कथ्यते तद्व्यावृत्तिश्च सिद्धः भवति तस्य च वार्तिकस्य बाहुल्कात् करणे घया प्रत्याख्यानं भगवता कृतम् भाष्यकारेण तत्रैव उक्तं कृत्यल्युटो बहुलम् इति बाहुल्कात् घय प्रत्ययः अत्र भट्टोजीदीक्षितेनापि तथा उत्पाद्यमासीत् यत्र करणघयन्तेन क्वचित् ग्रहणं भवति तदा तत् आश्रयणीयम् इति तत्र हरिदीक्षितः इत्थं स्वीकृतवान् यत् कुत्रापि चेत् करणघयन्ते नैव कार्यस्य सिद्धिर्भवति तत्र करणघयन्तस्यैव तत्र ग्रहणं कर्तुं शक्यते तत्र बाहुल्कात् तथा घय प्रत्यय स्वीकारे तथा तस्य व्याख्यानं भवितुमर्हति एवं रूपेण प्रतिपादितं तत्र उक्तमपि यत् तत्र उक्तं वर्तते कथयामि तावत्
तत्र कथयति यत्र तु करण व्युत्पत्त्यैव अर्थसंगतिः तत्र अगत्य अस्तु कृत्य लुट इति बाहुल्यकाल लुट एवं रूपेण तत्र कथयति। अत्र उपस्थापयति अपि यन्निमित्त वैकल्य प्रयुक्तोपदेशात् प्रवृत्तिस् तन्निमित्तातिरिक्त सर्वनिमित्तकत्वम् अतिदेशस्यापि इत्यस्य स्वरूपं प्रस्तौति। अर्थात यस्य निमित्तस्य वैकल्यस्य सत्त्वात् तत्र उपदेश शब्दस्य प्रवृत्तिर् न भवति, तत्र तन्निमित्तातिरिक्त सर्वनिमित्तकत्वं तस्य स्वीक्रियते। तो यत्र करणघयन्तम् उपदेश शब्दम् अनाश्रित्य तत्र कार्यं न संभवति तस्मिन् स्थल विशेषे करणघयन्तस्यापि उपदेश शब्दास्य ग्रहणं कर्तुं शक्यते। यत्र च भावघयन्तेनैव अर्थसंगतिः भवितुमर्हति तत्र भावघयन्तस्यैव तत्र स्वीकारः आवश्यकः। एवं रीत्या हरदत्तेनापि तथा स्वीकृतं तस्यैव विषये अत्र प्रतिपादयति यत् अत्र तस्य च वार्तिकस्य बाहुल्यकात् करणे घया इति तत्र करणे घयं स्वीकृत्य वार्तिकस्य प्रत्याख्यानं प्रस्तौति यत् अत्र लुट् विधानस्य आवश्यकता नास्ति। यतो हि भवतः कथनम् इत्थं वर्तते यत् करणे घय प्रत्ययः दुर्लभः, फलतः अत्र न भवितुमर्हति, यतो हि लुटा तस्य बाधः भवति इति कृत्वा करणघयन्तः घय तत्र करणघयन्तः उपदेशशब्दः दुर्लभः इति उच्यते। किन्तु अत्र कृत्यलुटो बहुलम् इत्यत्र बहुलग्रहणात् अत्र करणेपि घय प्रत्ययस्य सुलभत्वं भवति। अतः फलतः उपदेशने जनुनासिक इति न्यासः न करणीयः। यः पूर्वः न्यासः पाणिनिकृतः वर्तते उपदेशे जनुनासिक स एव न्यासः उचितः वर्तते। अत्र अपरोपि विचारः भवति। कः विचारः? किंच हलन्तमिति सूत्रे भावघयन्तोपदेशपदानुवृत्तौ भवतष्ठक्षसौ इत्यादि विहितेषु इति संज्ञानापत्तिः। अत्र इत्थं वक्तुं शक्यते यत् उपदेशे जनुनासिक इति सूत्रे उपदेशशब्दः भवतु नाम करणघयन्तः, किन्तु अत्र हलन्तमिति सूत्रे यः उपदेशशब्दः अनुवर्तते सः तत्र भावघयन्तस्य इति कस्यचित् उक्तिः वर्तते। तस्मिन् विषये नागेशः व्याख्याति हलन्तमिति सूत्रे भावघयन्त उपदेशपदानुवृत्तौ भवतष्ठक्षसौ इत्यादि विहितेषु इति संज्ञानापत्तिः। किं तात्पर्यं? कथं संज्ञानापत्तिः भवति? यतो हि भवतष्ठक्षसौ इति सूत्रे ठक् प्रत्ययः छस् प्रत्ययः इति उक्तः वर्तते। अत्र ठक् इत्यत्र यः ककारः सः अन्त्यः न भवति, छकारस्य अनन्तरं सत्त्वात्। एवं छस् इति यः सकारः सोऽपि अन्त्यः न भवति, औ इति विभक्तेः तत्र सत्त्वात्। फलतः ठक्षसौ इत्यत्र हलन्ति सूत्रस्य प्रवृत्तिर्न स्यात् इति कथनस्य आशयः। यद्यपि एतस्मिन् विषयेपि कश्चन तत्र विचारः भवति, तत्र प्रश्नः भवति किं सूत्रस्थस्यैव प्रत्यघटकस्य अनुबन्धस्य लोपः आविसिद् विधाने सति लोपः। पूर्वम् अत्र विचारः करणीयः। चेदुच्यते विधाने सति तत्र तद्घटकस्य अनुबन्धस्य लोपः भवति, तत् उचितं नास्ति। कथं? यतो हि प्रयोगे अनुबन्ध विनिर्मुक्तस्यैव प्रवृत्तिर्भवति, तत्रैव उपदेशत्वम् अपि वर्तते। सूत्रघटकस्यैव उपदेशत्वं, प्रयोगघटकस्य उपदेशत्वं नास्ति, आद्योच्चारणाभावः इति रीत्या सूत्रघटकः यः ठक् प्रत्ययः छस् प्रत्ययः तस्यैव अन्त्यस्य सकारस्य ककारस्य यः कश्चन अनुबन्धः तस्य लोपः भवति इति नियमः। किन्तु सः उपदेशस्य अन्त्यावयवस्य
ठक् छसौ इत्यत्र ठक् घटकः ककारोऽप्यन्त्यावयवः नास्ति, छस् घटकस्य सकारोऽप्यन्त्यावयवः नास्ति इति कृत्वा उभयोः अनुबन्धयोः अत्र इत्संज्ञा इव न स्यात्। अयं दोषः भवति उपदेश शब्दस्य भावगहयन्तस्य हलन्तमिति सूत्रे अनुवर्तनः। अतएव उच्यते भवतश्चसो इत्यादि विहितेषु इत्संज्ञानापत्तिः परस्य सत्त्वेन कादेः अन्त्यत्वाभावात्। परस्य अर्थात् ठक् इत्यत्र छकारस्य, छस् इत्यत्र औ इत्यस्य सत्त्वात् अत्र संज्ञा न भवति। यदि तु उपदेशे प्रत्ययत्वाद् विशिष्ट्यान्त्यो इत्यर्थः उच्यते तदा उपदेश इति व्यर्थः। यदा उच्यते यत् उपदेशे प्रत्ययात्वाद् विशिष्टः यः उपदेशः तस्य अन्त्यस्य लोपः तदा तु इत्थं भवितुमर्हति, किन्तु तदा तत्र आद्योच्चारणत्वाभावात् उपदेशत्वमेव न सिद्ध्यति, फलतः तस्य संज्ञा न भवितुमर्हेत् इति तत्र प्रतिपादयति। उपदेश इति व्यर्थम् अन्त्यपदसामर्थ्येनैव तल्लाभात्, यतोहि तत्र अन्त्यपदसामर्थ्येनैव तस्य लाभो भवति। अतएव अत्र सूत्रे, अत्र सूत्रे नाम हलन्त्यमिति सूत्रे उपदेशग्रहणस्य अनुबन्धः अनेकान्ता इत्यस्थितपक्षे अब्र आम् अटितः इति प्रयोजनम् उक्तम्। अनुबन्धः अनेकान्तः, अनेकान्तः नाम अनवयवः, तो अत्र अभाव अटितः इति प्रयोजनम् उक्तम्। तेन न तु उत्तरार्थम् इत्युक्तम्, उत्तरार्थं तस्य कथनं नास्ति। एवं न च करणसाधनोपदेश शब्दानुवृत्त्या सिद्धे हलन्त्य सूत्रे व्यवसितान्त्यमिति वक्तव्यम्। के पुनर्व्यवसिताः धातु प्रत्यय निपातागमादेशाः इति वार्तिकानुत्थानमिति वाच्यम्। उच्यते यदा उपदेश शब्दः कर्णघयन्त इति भवतः स्वीक्रियते तर्हि कर्णघयन्तेन उपदेशपदेन स्वतः एव धात्वादीनां ग्रहणतायाः सिद्धत्वात् पुनः अत्र हलन्तमिति सूत्रे तत्र व्यवसितान्त्यम् इति वक्तव्यम्। के पुनर्व्यवसिताः धातु प्रत्यय निपातागमादेशाः इति वार्तिकस्य तत्र कथनस्य आवश्यकता एव भवति। स्वयमेव तेषां ग्रहणं भवितुमर्हेत्। तो वार्तिकमिदम् उत्थापितं वार्तिककृता तेन ज्ञायते हलन्तमिति सूत्रे भावगहयन्तः एव उद्देशशब्दः वर्तते, तेन धात्वादीनां तथा ग्रहणाभावात् अत्र व्यवसितान्त्यम् इति वक्तव्यम् इति वार्तिकस्य कथनं तत्र स्पष्टं भवति। अत्र एतस्य समाधानम् एतस्य प्रश्नस्य विदधाति नागेशभट्टः। समुदायद्वारा अवयवस्यापि उपदेशकरणत्वात् तदन्तस्यापि लोपापत्तिः इत्याशयः। समुदायद्वारा अवयवस्यापि उपदेशकरणत्वात्, अर्थात् यः समुदायः उपदिष्टा भवति तस्य अवयवस्यापि उपदेशकरणत्वात् तदन्तस्यापि संज्ञा स्यात्, तथा न भवेत्। अतः व्यवसितान्त्यम् इति वक्तव्यम् इति कथनं जातं भाष्यकारस्य। भाष्यकृता च अन्त्यग्रहण सामर्थ्येन तस्य प्रत्याख्यानमपि कृतम्, अर्थात् तस्य आवश्यकता नास्ति। तत्र अनुबन्ध विशिष्टानां धातुत्वादितु धातुत्वाद् योगघटितत्वात् इति भवति। तत्र प्रश्नः भवति, यश्च प्रश्नः भटुदीक्षितेन उत्थापितः तस्य समाधानमपि तेन भिन्नतया विहितम्। यथा डुक्रियकरणे इति धातु, लूयच्छेदने इति धातु, डुपचस्पाके इति धातु। अत्र डु इति अचस् इत्यत्र चकारः षकारः, डुक्रिय तत्र डु इति क्रियति यकारः इति। एतेषां तत्र इत्संज्ञा कथं भवितुमर्हति? यतोहि तत्र धातु पाठे पठिताः ये धातवः सन्ति तेषां धातुसंज्ञैव नास्ति। धातुसंज्ञा अनुबन्ध विनिर्मुक्तस्य भवति।
फलतः तथा धातुत्वस्य अभावात् तेषां कथम् इति संज्ञा भवितुमर्हेत् इति प्रश्नः तत्र कृतः वर्तते प्रौढमनोरमायां। तस्य समाधानं तथैव दत्तं यत् भावखयन्तस्य उपदेशशब्दस्य स्वीकारात् तेषां धातूनां तत्र उपदेशत्वम् आद्योच्चारणरूप उपदेशपदार्थः तत्र वर्तते एव इति कृत्वा तेषां संज्ञा भवति। किन्तु यदि धातु प्रत्यय प्रातिपदिक निपात इत्येतेषां यदा ग्रहणं क्रियते तदा तत्र धातुत्वमेव नास्ति, धातुसंज्ञायाः अविधानात् तदा तेषां संज्ञा कथं भवितुमर्हति इति प्रश्नः। एतस्य समाधानं विदधाति अत्र यत् अनुबंध विशिष्टानां धातुत्वादि तु धातुत्व योग्य घटितत्व तत्र धातुत्वानां धातुत्व योग्यता घटितत्वम्। तो धातुत्व योग्यता घटितत्वं तत्र वर्तते धातुगणस्य पाठात् क्रियाबोधकत्वात्। यतो हि गणपठितत्वे सति क्रियावाचकत्वं धातुत्वं गणपठितत्वमपि तत्र वर्तते, क्रियावाचकत्वमपि वर्तते इति कृत्वा धातुसंज्ञा योग्यत्वं तत्र विद्यत एव इति कृत्वा धातुत्वेन तेषां ग्रहणं स्यात्। तद् घटकानाम् अनुबन्धानां संज्ञापि तैव रीत्या भवितुमर्हेत्। उपदेशशब्दस्य करणघयन्तस्य स्वीकारे न कश्चन दोषः इति धिया अत्र समादधाति। तत्र अनुबंध विशिष्टानां धातुत्वादि तु धातुत्वादि योग घटितत्वात् इति बोध्यम्। अत्र प्रश्नः भवति यत्र व्यवसित इति कथनेन यत्र उक्तं वर्तते धातु प्रातिपदिक प्रत्यय निपातागमादेशः, तत्र निपातस्य कथनं कथं वर्तते? यतो हि प्रातिपदिकस्य कथनं वर्तते। प्रातिपदिक पदेनैव निपातानापि ग्रहणं भवितुमर्हति। तर्हि निपात पदस्य तत्र सम्बन्धः कथं वर्तते? यतो हि तत्रोक्तं ये पुनर्व्यवसिताः धातु प्रातिपदिक प्रत्यय निपातागमादेशः। तत्र प्रातिपदिक शब्दस्य अपि कथनं वर्तते, निपात शब्दस्य अपि कथनं वर्तते। तर्हि निपात इति पदं तत्र व्यर्थम्, प्रातिपदिकेनैव तेषां संग्रहात् इति दोषः तत्र आयाति। तस्मिन् विषये उच्यते निपाताः सर्वथा वाचकाः न भवन्ति। यद्यपि नागेशभट्टः तत्र मञ्जूषायां तत्र उपसर्गातिरिक्त केषाञ्चित् निपातानां वाचकत्वमपि स्वीकरोति, किन्तु अन्ये कैयटप्रभृतयः सर्वथा निपातानां द्योतकत्वमेव स्वीकुर्वन्ति। मुख्यः सिद्धान्तः तत्र वैयाकरणानाम् अयमेव विद्यते यत् निपाताः सर्वथा द्योतकाः एव सन्ति, वाचकाः न सन्ति। एतस्मिन् विषये बहु व्याख्यातं वर्तते तत्र वैयाकरणभूषणसारे वैयाकरणभूषणग्रन्थे च। एवं तत्र उच्यते निपातानां द्योतकत्वेन ब्राह्मणवसिष्ठन्यायेन च पृथग्ग्रहणम्। यदा सर्वे ब्राह्मणाः आयाताः वसिष्ठोऽपि आयातः, यदा सर्वे ब्राह्मणाः समायाताः इति कथनेनैव ब्राह्मणत्वेन वसिष्ठस्यापि ग्रहणं भवति, तर्हि वसिष्ठोऽपि आयातः इति कथनस्य कः आशयः? तत्रोच्यते यद्यपि सर्वेपि ब्राह्मणाः ब्राह्मणत्वेन वसिष्ठस्यापि ग्रहणं भवति, किन्तु तत्र वसिष्ठे किञ्चित् वैशिष्ट्यं वर्तते, अतः तस्य कथनं पृथक्तया तत्र कृतं वर्तते। तथैव यद्यपि प्रातिपदिकपदेन निपातानां ग्रहणं भवति, किन्तु कश्चन विशेषः वर्तते निपातेषु। यतो हि तत्र सामान्यतया ते वाचकाः न भवन्ति, द्योतकाः भवन्ति इति कृत्वा निपातानां तत्र ब्राह्मणवसिष्ठन्यायेन पृथक्तया ग्रहणं वर्तते। एवं अपि च तेषां वाचकत्वम् अपि नास्ति, द्योतकत्वं वर्तते। एवं रीत्या तेषां निपातानां पृथग्ग्रहणं वर्तते। निपातानां द्योतकत्वेन ब्राह्मणवसिष्ठन्यायेन च, अत्र हेतुद्वयं दत्तं द्योतकत्वेन। तो द्योतकत्वेन इति
हेतु सत्त्वेपि अत्र ब्राह्मण विशिष्ट न्याय इति कथनस्य किं तात्पर्यम्? अत्र इत्थमस्ति, यतो हि द्योतकत्वमपि अर्थवत्ता द्योतकः यः द्योत्याः यः अर्थः तम अर्थम आदाय अर्थवत्ता यथा अन्येषु प्रातिपदिकेषु वर्तते तथैव निपातेषु अपि वर्तते। अर्थवत्वस्य तत्र सत्त्वात् पुनः तस्य कथनस्य पृथक्तया कथनस्य तत्र न कश्चन हेतुः सिद्ध्यति। तथा फलतः अत्र ब्राह्मण विशिष्ट न्यायनिक कथनं वर्तते तेषां वैशिष्ट्यबोधनाय। यथा वसिष्ठस्य तत्र वैशिष्ट्यं विद्यते वसिष्ठोऽपि याता इति कथनेन, तथैव अत्र निपातानां पृथक् कथनेनापि तेषां वैशिष्ट्यं बोध्यते इति कृत्वा तेषां पृथक् ग्रहणं वर्तते। अत्र व्यवसितत्वं धातूनां किं? व्यवसिताः के पुनर्व्यवसिताः? धातु प्रातिपदिक प्रत्यय निपातानामादेशाः इति कथनस्य कः आशयः? तेषां व्यवसितत्वं किमस्ति? तत्र उच्यते व्यवसितत्वं च धातुत्वादिना परिच्छिन्नत्वम्। तो धातुत्वादिना परिच्छिन्नत्वं, धातुत्व धर्मावच्छिन्न, प्रातिपदिकत्वावच्छिन्न, निपातत्वावच्छिन्न, आगमत्वावच्छिन्न, प्रत्ययत्वावच्छिन्न एवं रूपेण तेषां तत्धर्मावच्छिन्नत्वेन परिज्ञानाय तथा क्रियते। फलतः धातुत्वेन धातूनामेव ग्रहणं भवति, अन्येषां न भवति। प्रातिपदिकत्वावच्छिन्नाः ये शब्दाः सन्ति तेषामेव ग्रहणं भवति, ये तत्र प्रातिपदिकाः न सन्ति तेषां ग्रहणं न भवति। प्रातिपदिकानां प्रातिपदिकसंज्ञकाः एवमेव सर्वत्र बुद्ध्यं द्वेषत्वं धातुत्वादिना परिच्छिन्नत्वात् इति कैयटः एतस्य व्याख्यानं कृतवान्। एवञ्च उदश्वितादि प्रातिपदिकान्त्यस्यापि लोपः प्राप्नोति। यतो उदश्वित प्रभृतयः ये प्रातिपदिकाः तत्र उक्ताः सन्ति सूत्रेषु तेषामपि ग्रहणं स्यात्। तत्र तेषां दोषवारणाय वार्तिककारः कथयति प्रातिपदिकानां प्रतिषेधः वाच्यः अकृत्तद्धितानाम्। अर्थात ये एवं भूताः प्रातिपदिकसंज्ञकाः शब्दाः ये सन्ति तेषाम् अन्त्यस्य इति संज्ञा न भवति, किन्तु ये तेष्वपि ये कृदन्ताः सन्ति तद्धितान्ताः शब्दाः सन्ति तेषां प्रातिपदिकसंज्ञकानाम् अन्त्यस्य लोपः भवति। तात्पर्यम् अत्र इत्थं किमर्थम् उक्तम्? यत् ये प्रातिपदिकसंज्ञकाः तद्धितान्ताः सन्ति अथ च कृदन्ताः सन्ति तेषां संज्ञा भवति। यथा कारकः इति शब्दः वर्तते, तत्र कारकः इति प्रातिपदिकं यद् वर्तते, तो कारक इति शब्दः लौल् प्रत्ययान्तत्वात् अत्र कृदन्तः भवति। अत्र कस्य इति संज्ञा प्राप्तुमर्हति? तस्यापि तत्र संज्ञस्य प्राप्तिरेव नास्ति। इत्थं कश्चन वक्तुं शक्नुयात्। तस्मिन् विषये उच्यते प्रातिपदिक संज्ञा कृदन्तानां तद्धितानां कदा भवति? यथा तत्र करोति इति कारकः, तो करोति इति कारकः इति असः क्री इत्यस्मात् डबुल इति प्रत्ययः भवति। क्री डबुल इत्यवस्थायामेव तेषां तत्र यतो हि डबुल इत्यत्र उ इत्यवशिष्यते, यतो हि अनुबन्ध विनिरुक्तस्य वित् संज्ञा भवति इति कृत्वा उ इत्यवशिष्यते। अनन्तरं तस्य प्रातिपदिक संज्ञा भवति। पश्चात् उ इत्यस्य स्थाने योर्नाको इति अक आदेशे कृते सति गुणे च कृते सति कारक इति शब्दस्य। अनन्तरं कारक इति पदे पुनः प्रातिपदिकत्वारोपः भवति एकदेशीविकृतमन्यायेन, तदा तस्य प्रातिपदिकत्वात् स्वादिविभक्तयः भवन्ति। एवमेव तद्धितादिषु, अर्थात् यस्मिन् समये प्रत्ययः उत्पद्यते, यथा तत्र औपगमः इत्यत्र उपगोरपत्यम् औपगमः, अत्र अलौकिक विग्रह वाक्यं भवति उपगो उपगु नस् अत्र अणि। अस्यावस्थायाम् एतस्य प्रातिपदिक संज्ञा, अनन्तरं तस्य संज्ञाधिकार्यं स्वाधिकारी कृते सति औपगमः इति सिद्ध्यते। तो तत्र प्रत्यय विधान समये तेषां प्रातिपदिक संज्ञा भवति। फलतः प्रातिपदिक संज्ञायां सत्यां
अनन्तरं तत्र लोपस्य अनापत्ति स्यात् चेत् प्रातिपदिकानां प्रतिषेधः इत्येव वार्तिकं स्यात्। चेत् प्रातिपदिकानां प्रतिषेधो वाच्यो अकृत् तद्धितानाम् इत्युच्यते तर्हि कृदन्तेषु तैतान्तेषु च दोषः न भवति। अतएव कुंभकारः इत्यादौ अपवाद विषय परिहारेण उत्सर्ग प्रवृत्तेः पूर्वं प्रातिपदिकत्वे णादिलोपो न स्यात्। अर्थात यदा अत्र अपवाद कुंभकार कुंभकार कुंभ अस्कार इत्यत्र अपवाद विषय परिहारेण उत्सर्ग प्रवृत्तेः पूर्वं यत् प्रातिपदिकत्वं तदा तस्मिन् यतो हि तत्र विचारो विविधा वर्तते। केषाञ्चित् मते तत् अनुबन्ध विनिवृत्तस्यैव प्रत्ययस्यात् प्रत्ययादेः प्रवृत्तिर्भवति, केषाञ्चित् मते अनुबन्ध सहितस्य प्रवृत्तिर्भवति पक्षद्वये। तो यस्मिन् पक्षे सानुबन्धस्य प्रवृत्तिर्भवति इति पक्षः तस्मिन् समये कुंभ अस् क्री अण् इत्यवस्यां प्रातिपदिक संज्ञा क्रियते चेत् तर्हि प्रातिपदिकस्य अन्त्यस्य णकारस्य संज्ञा नापत्तिः स्यात्। अतएव उच्यते अवाद विषय परिहारेण उत्सर्ग प्रवृत्तेः पूर्वं प्रातिपदिकत्वे णादिलोपो न स्यात्। एतदर्थम् अकृत इति कृतं तत्र फलाभावेन फलाभावान्नेत् संज्ञा इत्यादिना भाष्य व्याख्या। भाष्यकारः कथयति अत्र प्रातिपदिकस्य अन्त्यस्य इत संज्ञा विधाने चेत् किमपि फलं भवति तर्हि इत संज्ञा कार्य, चेत् न भवति तर्हि इत संज्ञा न करणीया। यतोहि प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते चेत् अयं नियमः वर्तते तर्हि यदा मन्दस्य अपि प्रवृत्तिर्न भवति तर्हि शास्त्रस्य प्रवृत्तिर्कथं स्यात्। इत संज्ञा विधायकं यत् शास्त्रं तत् शास्त्रं तत्रैव प्रवर्तते यत्र इत संज्ञायाः प्रयोजनं किञ्चित् भवेत्। इत संज्ञायाः प्रयोजनं लोपोऽपि भवति अन्यदपि कार्यं भवति इति कृत्वा यत् किमपि कार्यं भवेत् चेत् तर्हि इत संज्ञा तत्र करणीया भवति। किन्तु प्रातिपदिक संज्ञायाः इत्त्वविधाने न किमपि प्रयोजनम्। अपि च सिद्धान्ततया प्रत्यागमादीनामपि प्रवृत्तिः अनुबन्धविनिर्मुक्तस्यैव भवति। फलतः तत्रापि संज्ञायाः किमपि प्रयोजनं नास्ति इति कृत्वा एतत् वार्तिकं यद् वर्तते प्रातिपदिकानां प्रतिषेधो वाच्यो कृत्तथितानाम् एतस्य आवश्यकता नास्ति। एवं रीत्या भाष्यकारेण एतस्य वार्तिकस्य प्रत्याख्यानं विहितं। तत्र फलाभावेन संज्ञा इत्यादिना भाष्य प्रत्याख्यानम्। अत्र आद्योच्चारणार्थक उपदेश पदानुवृत्तौ तु अस्य वार्तिकस्य अनुत्थानमेव स्यात्। यतो हि प्रातिपदिकानां तत्र आद्योच्चारणता नास्ति, गुणैः प्रापणत्वं वर्तते, तद् उद्देशत्वं वर्तते, तद् उपदेशत्वं। फलतः तेषां तत्र इत्संज्ञायाः प्राप्तिरेव नास्ति। यदा प्राप्तिरेव नास्ति तर्हि तस्याः इत्संज्ञायाः प्रतिषेधाय प्रातिपदिकानां प्रतिषेधो वाच्यो कृत्तधितान्तानाम् इति वार्तिकस्य कथनस्य का आवश्यकता। अनेन ज्ञायते यत् वार्तिककारेण यदुत्थापितं यत् तेन कर्णघ्रयन्तं मत्वैव तथा उपस्थापितम्, अतः तस्य उत्थानस्य तद्रीत्यैव तस्य प्रत्याख्यानस्य यत् कथनं भाष्यकारस्य वर्तते तच्चरितार्थं भवति। यतो हि कारणमस्ति उद्देशस्य प्रातिपदिकानां नोपदेशः इति आदेश उद्देशेषु इति भाष्यकारेण तत्र उक्तं वर्तते। फलतः तद् भाष्य व्याख्यानात् अत्र तस्य प्रवृत्तिरेव न स्यात्। एतद् भाष्यैकवाक्यतया पश्चिमसानिकान्तस्थे अग्रहण प्रातिपदिकानाम् उपदेशः कर्तव्यः। मंचकः मंजको मा भूत् इति भाष्ये उपदेश शब्दः ग्रहणं कर्तव्यम् इत्यर्थकः वर्तते। तो तच्चानुवाद रूपमेव संदेह निवर्तकत्वं बोध्यम्। एवं रीत्या अत्र एतावता नागेश भट्टेन प्रतिपादितं
यत् उपदेशे जन्मासिक इति सूत्रे यः उपदेश शब्दः सः करणघयन्तः एव स्वीकरणीयः न तु भावघयन्तः यतो हि तथा स्वीकारे यः विचारः अत्र सञ्जातः तत्र अनेकाः अनुपपत्तयः भवितुमर्हन्ति इति कृत्वा तत्र करणघयन्तः उपदेशशब्दः तत्र स्वीकरणीयः। अग्रेपि अत्र विचारः एतस्मिन् विषये वर्तते। सः विचारः कीदृशः इति विषये श्वः पुनः एतस्मिन् विषये चर्चा भविष्यति। अधुना अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।